శ్రీ గురుభ్యో నమః. శ్రీ విష్ణు సహస్రనామ స్తోత్రంలోని పూర్వపీఠిక నేర్చుకుందాం. ఓం శుక్లాంబరధరం శుక్లాంబరధరం విష్ణుం విష్ణుం శశివర్ణం శశివర్ణం చతుర్భుజం చతుర్భుజం ప్రసన్నవదనం ప్రసన్నవదనం ధ్యాయేత్ ధ్యాయేత్ సర్వ సర్వ విఘ్నోపశాంతయే. విఘ్నోపశాంతయే. శుక్లాంబరధరం విష్ణుం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. సర్వవిఘ్నోపశాంతయే. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య యస్య విరద విరద వక్త్రాద్యా వక్త్రాద్యా పారిషద్యా పారిషద్యా పరశతం పరశతం విఘ్నం విఘ్నం నిఘ్నంతి నిఘ్నంతి సతతం సతతం విశ్వక్సేనం విశ్వక్సేనం తమాశ్రయే. తమాశ్రయే. యస్య యస్య విరద విరద వక్త్రాద్యాః వక్త్రాద్యాః పారిషద్యాః పారిషద్యాః పరశతం పరశతం విఘ్నం విఘ్నం నిఘ్నంతి నిఘ్నంతి సతతం సతతం విశ్వక్సేనం విశ్వక్సేనం తమాశ్రయే. తమాశ్రయే. యస్యద్విరద వక్త్రాద్యాః యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం పారిషద్యాః పరశతం విఘ్నం నిఘ్నంతి సతతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. విశ్వక్సేనం తమాశ్రయే. యస్యద్విరద వక్త్రాద్యాః యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం పారిషద్యాః పరశతం విఘ్నం నిఘ్నంతి సతతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. విశ్వక్సేనం తమాశ్రయే. యస్యద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. మూడవ శ్లోకం. వ్యాసం వ్యాసం వసిష్ఠనప్తారం వసిష్ఠనప్తారం శక్తేః శక్తేః పౌత్రమకల్మషం పౌత్రమకల్మషం పరాశరాత్మజం పరాశరాత్మజం వందే వందే సుఖతాతం సుఖతాతం తపోనిధిం తపోనిధిం వ్యాసం వ్యాసం వసిష్ఠనప్తారం
वसिष्ठनप्तारम् शक्ते पौत्रमकल्मषम् पौत्रमकल्मषम् पराशरात्मजम् पराशरात्मजम् वन्दे सुकतातम् तपोनिधिम् व्यासं वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासं वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये
नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। वासिष्ठाय नमो नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय अविकाराय शुद्धाय शुद्धाय नित्याय नित्याय परमात्मने परमात्मने सदैकरूप सदैकरूप रूपाय रूपाय विष्णवे विष्णवे सर्वजिष्णवे सर्वजिष्णवे अविकाराय अविकाराय शुद्धाय शुद्धाय नित्याय नित्याय परमात्मने परमात्मने सदैकरूप सदैकरूप रूपाय रूपाय विष्णवे विष्णवे सर्वजिष्णवे सर्वजिष्णवे अविकाराय शुद्धाय अविकाराय शुद्धाय नित्याय परमात्मने नित्याय परमात्मने सदैकरूपरूपाय सदैकरूपरूपाय विष्णवे सर्वजिष्णवे विष्णवे सर्वजिष्णवे अविकाराय शुद्धाय अविकाराय शुद्धाय नित्याय परमात्मने नित्याय परमात्मने सदैकरूपरूपाय सदैकरूपरूपाय विष्णवे सर्वजिष्णवे विष्णवे सर्वजिष्णवे अविकाराय शुद्धाय नित्याय परमात्मने अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे सदैकरूपरूपाय विष्णवे सर्वजिष्णवे अविकाराय शुद्धाय नित्याय परमात्मने अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य यस्य स्मरण स्मरण मात्रेण मात्रेण जन्म संसार जन्म संसार बन्धनात् बन्धनात् विमुच्यते विमुच्यते नमस्तस्मै नमस्तस्मै विष्णवे विष्णवे
प्रभविष्णवे प्रभविष्णवे यस्य यस्य स्मरण स्मरण मात्रेण मात्रेण जन्म जन्म संसार संसार बन्धनात् बन्धनात् विमुच्यते विमुच्यते नमस्तस्मै नमस्तस्मै विष्णवे विष्णवे प्रभविष्णवे प्रभविष्णवे यस्य स्मरणमात्रेण यस्य स्मरणमात्रेण यस्य स्मरणमात्रेण यस्य स्मरणमात्रेण जन्म संसारबन्धनात् जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे यस्य स्मरणमात्रेण यस्य स्मरणमात्रेण जन्म संसारबन्धनात् जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो ॐ नमो विष्णवे विष्णवे प्रभविष्णवे प्रभविष्णवे ॐ नमो ॐ नमो विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रीवैशम्पायन उवाच श्रुत्वा श्रुत्वा धर्मान् धर्मान् अशेषेण अशेषेण पावनानि च पावनानि च सर्वशः सर्वशः युधिष्ठिरः युधिष्ठिरः शान्तनवम् शान्तनवम् पुनरेवाभ्य पुनरेवाभ्य भाषत भाषत श्रुत्वा धर्मान् श्रुत्वा धर्मान् अशेषेण अशेषेण पावनानि च पावनानि च सर्वशः सर्वशः युधिष्ठिरः युधिष्ठिरः शान्तनवम् शान्तनवम् पुनरेवाभ्य पुनरेवाभ्य भाषत भाषत श्रुत्वा धर्मानशेषेण श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत पुनरेवाभ्यभाषत श्रुत्वा धर्मानशेषेण श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् युधिष्ठिरः शान्तनवम्
पुनरेवाभ्यभाषत पुनरेवाभ्यभाषत श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभम् किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभम् किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभम् किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभम् किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन् मुच्यते जन्तुः जन्म संसार बन्धनात् को धर्म
सर्वधर्माणां भवतः परमो मतः किं जपन् मुच्यते जन्तुः जन्म संसार बन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसार बन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन्
स्तुवन्नमस्यंश्च स्तुवन्नमस्यंश्च यजमानस्तमेव च यजमानस्तमेव च तमेव चार्चयन्नित्यम् तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च यजमानस्तमेव च तमेव चार्चयन्नित्यम् तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च यजमानस्तमेव च तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनम् अनादिनिधनम् विष्णुम् सर्वलोक महेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् अनादिनिधनम् विष्णुम् सर्वलोक महेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानां कीर्तिवर्धनम् लोकनाथम् महद्भूतम्
सर्वभूत सर्वभूत भवोद्भवम् भवोद्भवम् ब्रह्मण्यम् ब्रह्मण्यम् सर्वधर्मज्ञम् सर्वधर्मज्ञम् लोकानाम् लोकानाम् कीर्तिवर्धनम् कीर्तिवर्धनम् लोकनाथम् लोकनाथम् महद्भूतम् महद्भूतम् सर्वभूत सर्वभूत भवोद्भवम् भवोद्भवम् ब्रह्मण्यम् सर्वधर्मज्ञम् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् सर्वभूतभवोद्भवम् ब्रह्मण्यम् सर्वधर्मज्ञम् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् सर्वभूतभवोद्भवम् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे एष मे सर्वधर्माणाम् सर्वधर्माणाम् धर्मोऽधिक धर्मोऽधिक तमोमतः तमोमतः यद्भक्त्या यद्भक्त्या पुण्डरीकाक्षम् पुण्डरीकाक्षम् स्तवैरर्चे स्तवैरर्चे नरः सदा नरः सदा एष मे एष मे सर्वधर्माणाम् सर्वधर्माणाम् धर्मोऽधिक धर्मोऽधिक तमोमतः तमोमतः यद्भक्त्या यद्भक्त्या पुण्डरीकाक्षम् पुण्डरीकाक्षम् स्तवैरर्चे स्तवैरर्चे नरः सदा नरः सदा एष मे सर्वधर्माणाम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमोमतः धर्मोऽधिकतमोमतः यद्भक्त्या पुण्डरीकाक्षम् यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा स्तवैरर्चे नरः सदा एष मे सर्वधर्माणाम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमोमतः धर्मोऽधिकतमोमतः यद्भक्त्या पुण्डरीकाक्षम् यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा स्तवैरर्चे नरः सदा एष मे सर्वधर्माणाम् धर्मोऽधिकतमोमतः एष मे सर्वधर्माणाम् धर्मोऽधिकतमोमतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चे नरः सदा
एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् परमं यो महद्ब्रह्मा परमं यः परायणम् परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता
पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पाप भयापहम् तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पाप भयापहम् तस्य लोक प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे
शृणु पापभयापहम् शृणु पापभयापहम् तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान्
देवकीसुतः देवकीसुतः ऋषिर्नाम्नां ऋषिर्नाम्नां सहस्रस्य सहस्रस्य वेदव्यासो वेदव्यासो महामुनिः महामुनिः छन्दोनुष्टुप् छन्दोनुष्टुप् तथा देवो तथा देवो भगवान् भगवान् देवकीसुतः देवकीसुतः ऋषिर्नाम्नां सहस्रस्य ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः भगवान् देवकीसुतः ऋषिर्नाम्नां सहस्रस्य ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः भगवान् देवकीसुतः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृताम् अमृतां सूद्भवो सूद्भवो बीजं बीजं शक्तिर् शक्तिर् देवकीनन्दनः देवकीनन्दनः त्रिसामा त्रिसामा हृदयं हृदयं तस्य तस्य शान्त्यर्थे शान्त्यर्थे विनियुज्यते विनियुज्यते अमृताम् अमृतां सूद्भवो सूद्भवो बीजं बीजं शक्तिर्देवकीनन्दनः शक्तिर्देवकीनन्दनः त्रिसामा त्रिसामा हृदयं तस्य हृदयं तस्य शान्त्यर्थे शान्त्यर्थे विनियुज्यते विनियुज्यते अमृतां सूद्भवो बीजम् अमृतां सूद्भवो बीजं शक्तिर्देवकीनन्दनः शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते शान्त्यर्थे विनियुज्यते अमृतां सूद्भवो बीजं शक्तिर्देवकीनन्दनः
अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं विष्णुं जिष्णुं जिष्णुं महाविष्णुं महाविष्णुं प्रभविष्णुं प्रभविष्णुं महेश्वरं महेश्वरम् अनेकरूप अनेकरूप दैत्यान्तं दैत्यान्तं नमामि नमामि पुरुषोत्तमं पुरुषोत्तमम् विष्णुं विष्णुं जिष्णुं जिष्णुं महाविष्णुं महाविष्णुं प्रभविष्णुं प्रभविष्णुं महेश्वरं महेश्वरम् अनेकरूप अनेकरूप दैत्यान्तं दैत्यान्तं नमामि नमामि पुरुषोत्तमं पुरुषोत्तमम् विष्णुं जिष्णुं महाविष्णुं विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् नमामि पुरुषोत्तमम् विष्णुं जिष्णुं महाविष्णुं विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् नमामि पुरुषोत्तमम् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् ॐ ॐ अस्य श्री विष्णो दिव्यसहस्रनाम दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु
श्रीमहाविष्णु परमात्मा परमात्मा श्रीमन्नारायणो देवता श्रीमन्नारायणो देवता अस्य श्री विष्णो दिव्यसहस्रनाम दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतां सूद्भवो भानुरिति बीजम् देवकीनन्दन स्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः अमृतां सूद्भवो भानुरिति बीजम् देवकीनन्दन स्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् साङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणि रक्षोभ्य इति नेत्रम् त्रिसामासामग सामेति कवचम् शङ्खबृन्नन्दकी चक्रीति कीलकम् साङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणि रक्षोभ्य इति नेत्रम् त्रिसामासामग सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शन काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुः प्रीत्यर्थे सहस्रनाम जपे पारायणे
विनियोगः विनियोगः आनन्दम् आनन्दम् परब्रह्मेति योनिः परब्रह्मेति योनिः ऋतुः सुदर्शनः ऋतुः सुदर्शनः काल इति दिग्बन्धः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुः प्रीत्यर्थे श्रीमहाविष्णुः प्रीत्यर्थे सहस्रनामजपे सहस्रनामजपे पारायणे पारायणे विनियोगः विनियोगः अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां सोद्भवो भानुरिति बीजम् देवकीनन्दनस्रष्टेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकम् साङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे पारायणे विनियोगः